वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तरङ्गाय मिथिलानगरीपते भाग्यानां परिपाकाय भव्यरूपाय मङ्गलम् पितृभक्ताय शतनं पार्श्ववेदाय सीतया नन्दिताखिललोकाय रामभद्राय मङ्गलम् तत्साङ्केतवासाय चित्रकूटविहारिणे सेव्याय सर्वेभ्यः धीरोधाराय मङ्गलम् सौमित्राणाचार्याचापपाणासितारिणे संसेव्याय सदा भक्त्या स्वामिने मङ्गलम् दण्डकारण्यवासाय खण्डितामरशत्रवे रुद्राय भक्ताय मुक्तिदायास्तु मङ्गलम् सादरं शिवैरत्ताफलमुराविलाक्षिणे सौलभ्यपरिपूर्णाय सद्गोदिताय मङ्गलम् हनुमत्समवेताय हरिषाविश्वदायिने वायुप्रवदनायास्तु महावीराय मङ्गलम् श्रीमते कबीराय श्रीतमङ्गितसिन्धवे विद्याक्षराजाय रणवीराय मङ्गलम् आसाद्यगैर्दिव्यामभिषिक्ताय श्रीयः राजाधिराजराजाय रामभद्राय मङ्गलम् श्रियकान्ताय कल्याणनिधे निधे दिना श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् मङ्गलम् वासुदेवाय मङ्गलम् गुणसिद्धये मङ्गलानां निवासाय राधाद्रीशाय मङ्गलम् लक्ष्मीकरराक्षाय साक्षात् श्रीमत्सवत्सदे श्रीमङ्गलाय सर्वेषां श्रीरङ्गेशाय मङ्गलम् अश्वत्थेन्द्रकस्तूरे आसनवासितोरसे श्रीरस्यनादाय देवराजाय मङ्गलम् कमलाकुलकस्तूरे कर्तमाङ्कितवत्सले यादवानिवासाय सम्पद्पुत्राय मङ्गलम् नीलाचलनिवासाय नित्याय परमात्मने सुभद्रा प्राणनादाय श्रीजगन्नाथाय मङ्गलम् स्वोत्तिष्ठमालिका बन्धबन्धबन्धुरनिष्ठवे विष्णुतीर्थतनूजाय गोदायै नित्यमङ्गलम् श्रीनगरा महापुर्यां कामराज्ञतरेयते श्रीनिर्मूलधाम्ने षडगोपाय मङ्गलम् श्रीशोभा सैन्यनाथो वा श्रीपतिर्वेदसात्विकैः विग्रहाय महाप्राज्ञै भाष्यकाराय मङ्गलम् तुलामूलावतीर्णाय तोषिताञ्जलसूरये सौम्यजामातमुने शेषां छायास्तु मङ्गलम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि उल्लङ्घ्य सिन्धो सलिलं सलिलं विश्वोपवतीं जनकात्मजायाः आदाय तेने वदावदनुतां नमामि प्राञ्जलिराञ्जनेयम् विशिष्टाद्वैतसिद्धान्तप्रचारे कविराये श्रीमन्नारायणाचार्य स्वामिने नित्यमङ्गलम् यादवप्रबन्धसम्पूज्यशरणात्मने श्रीमन्नारायणाचार्य विराजाय मङ्गलम् मङ्गलावशासनपरेयुराचार्य पुरोगमे सर्वैश्च पूर्वैराचार्यै सद्गुरुवाय